शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः शरीरवां मनोभिर्यत् कर्म प्रारभते नर न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः